व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महासभ्यास्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि अजादेर्द्वितीयस्य इति सूत्रस्य व्याख्यानं चलति। अत्र विचारः यः प्रचलति स अस्ति यदा अजादिषु धातुषु यदा द्वित्वस्य विधानं भवति तदा अजादिर्द्वितीयस्य इति नियमनात् द्वितीयस्य एकाचः द्वे भवतः तर्हि प्रथमस्य एकाचः भवति न वा इत्येव विचारः प्रचलति। तत्र प्रतिपादितं यत् यदा प्रथम द्विवचनस्य द्वितीय द्विवचनस्य च प्राप्तिर्भवति तदा तक्र कौण्डिन्य न्यायेन द्वितीय द्विवचनं प्रथम द्विवचनस्य बाधकं भवति इति प्रतिपादितम्। एवं रीत्या अत्र भाष्यदृष्ट्यापि विचारः सञ्जातः। अथ च कैयटेन यत् प्रतिपादितं तद्रीत्योपि विचारः सञ्जातः। अग्रे तावत् तत्र विचारः भवति तत्र पूर्वस्याचः निवृत्तौ व्यञ्जनस्य अनिवृत्तिर्वक्तव्या। अत्र यथाभूतः यः प्रथमः एकाच वर्तते यदा तस्य दुर्वचनं प्राप्तं तदा तथाभूतस्य द्वितीय द्विर्वचनेन प्रथम द्विर्वचनस्य बाधा भवति इति पूर्वम् उक्तमासीत्। तो पूर्वस्य प्रथमस्य एकाचः निवृत्तौ व्यञ्जनस्य अनिवृत्तिर्भवति अर्थात् व्यञ्जनस्य निवृत्तिर्न भवति इति वक्तव्यम्। यथा अटिटिशति इत्यत्र तो प्रथमः एकाच भवति अ इति। अत्र व्यञ्जनस्य ट इत्यस्य निवृत्तिर्न भवति तेन यः इकारः वर्तते तेन सह सम्बद्धः टी इति द्वितीय एकाच सन् द्वित्वं लभते तेन अटिटिशति इति रूपं जायते। यतोहि कश्चन नियमः न भवेत् चेत् तेन यथा प्रथमस्य एकाचः निवृत्तिर्भवति एवमेव तत् घटकस्य व्यञ्जनस्यापि निवृत्तिः स्यात्। अतः तादृशः प्रयत्नः कश्चन करणीयः इति एतद्विषये अयं विचारः समुत्थितः। कैयटोऽपि तथैव कथयति यथाभूतस्य प्रथमस्य एकाचः द्विवचनं प्राप्तं तथाभूतस्य द्वितीय द्विवचनेन बाध्यम् यतोहि सव्यञ्जनस्य प्राप्तम् इति व्यञ्जनानामपि द्विवचन बाधप्रसङ्गः अत्र स्यात् इति प्रतिपादितम्। वार्तिककारः एतस्मिन् विषये वदति
तत्र पूर्वस्य अचः निवृत्तौ व्यञ्जनस्य अनिवृत्तिः अशासनात् पूर्वस्य इति वार्तिकम्। वार्तिकं कथयति तत्र पूर्वस्य अचः निवृत्तौ यतो हि अजादेर् द्वितीयस्य इति नियमस्य सत्वात् अत्र पूर्वस्य अचः निवृत्तौ व्यञ्जनस्य अनिवृत्तिः स्वयमेव सिद्धा भवति। कथम्? व्यञ्जनस्य अनिवृत्तिः स्वयमेव सिद्धा वर्तते अशासनात् पूर्वस्य। तस्य तु व्यञ्जनस्य प्राप्तमेव नास्ति अशासनात् पूर्वस्य अशासनात्। नेदं वयं पूर्वस्य प्रतिषेधं सिष्मः। अत्र वयं पूर्वस्य प्रतिषेधं न सिष्मः। किं तर्हि द्वितीयस्य दुर्वचनम् आरभामहे। प्रथमस्य दुर्वचनस्य निषेधः अस्माभिः न क्रियते। एकाचो द्वे प्रथमस्य इति सूत्रम्। अनन्तरम् अजादेर् द्वितीयस्य तो बाधकत्वेन प्रवर्तते। अशासनात् पूर्वस्य अशासनात् नेह वयं पूर्वस्य प्रतिषेधं सिष्मः। किं तर्हि द्वितीयस्य द्विर्वचनम् आरभामहे। व्यञ्जनानि पुनः नट भार्यावत् भवन्ति। व्यञ्जनानि कथं भवन्ति? यथा नट भार्या येन सह अभिनयं करोति तस्य भार्या भवति अभिनय काले। एवमेव नट भार्यावत् इति उत्तरं दत्तम्। तद् यथा नटानां स्त्रियः रङ्गगताः यो यः पृच्छति कस्य यूयं तं तं तव तव इत्याहुः। नट भार्या तथा वदति कस्य यूयं यदा कश्चन वदति तं प्रश्नकर्तारं तव इत्याहुः। एवं व्यञ्जनानि अपि तथैव भवन्ति। यस्य यस्य अचः कार्यमुच्यते तं तं भजन्ते व्यञ्जनानि। अर्थात् तस्य अवयवत्वेन तेषां स्वरूपं भवति समुदायत्वात्। अतएव अशासनात् पूर्वस्य इत्यस्य व्याख्यानं कैयटः करोति अप्राप्त्यनुमानं बाधः। अप्राप्त्यनुमानं बाधः नहि प्रमाणेन प्राप्तुं बाधितुं शक्यते। प्रमाणत्व अविशेषात् अप्राप्त्यनुमानं बाधः। अप्राप्तेः अनुमानं बाधा भवति। अत्र अप्राप्तिः न वर्तते अनेन ज्ञाते बाधा वर्तते। नहि प्रमाणेन प्राप्तुं बाधितुं शक्यते। केनचित् अत्र प्रथमस्य एकाचः द्वे तत्र उक्तं वास्तवं वर्तते तस्य बाधकः कश्चन न भवितुमर्हति। नहि प्रमाणेन प्राप्तुं बाधितुं शक्यते। प्रमाणत्व अविशेषात्। अर्थात् प्रमाणं भवति। प्रमाण सामान्य विशेष अविशेषात्। तस्मात् अजादि धातु द्वितीय द्विर्वचन विषये प्रथम द्विर्वचनं न विहितं न प्रतिषिद्धम्। प्रथम द्विर्वचनं तत्र विहितमपि न भवति प्रतिषिद्धमपि न भवति। कथं? नट भार्यावच्च व्यञ्जनानि भवन्ति। यथा पूर्वम् उक्तं यथा नट भार्या वर्तते। भाष्यकारः कथितवान् तथा तदेव उदाहरणमत्र प्रस्तौति। प्रदीपकारोऽपि नट भार्यावत् तस्य स्वरूपं भवति व्यञ्जनस्य। व्यञ्जनानि द्वितीय एकाचान्तर्भावात् तानि द्विरुच्यन्ते।
यथा अट् इति चेत् अत्र अट् इत्यस्य द्वित्वमुच् तर्हि टकारः अकारस्य अवयवः स्यात्। अट् इति समुदाय अवयवः इत्यर्थः। अकारस्य नहीं, अट् इति समुदायस्य अवयवः स्यात्, एकाच् इति समुदायस्य। अजादिर्द्वितीयस्य इत्युच्यते यदा द्वितीयस्य एकाचः द्वित्वं तर्हि टकारः इ इत्यनेन सम्बद्धः सन् टी इति स्वरूपं यद् भवति द्वितीयस्य एकाचः तस्य द्वये भवतः। अतएव कैयटः कहते द्वितीय एकाचान्तर्भावात् तानि विरुच्यन्ते इत्यर्थः। तात्पर्यं किमस्ति? अत्र प्रथमस्य एकाचः द्वितीयस्य प्रतिषेधः न भवति, द्वितीयस्य एकाचः द्वित्वं भवति इति अर्थतः एव प्रथमस्य एकाचः द्वित्वं न भवति, किन्तु प्रतिषेधः तस्य नास्ति इति तात्पर्यम्। अग्रे तावत् वार्तिकं वर्तते द्रादि प्रतिषेधाच्च। इन्द्रादि अर्थात न दरा इति संयोग विषये द्वित्वस्य प्रतिषेधः भवति। नन्द्राः संयोगादयः इति प्रतिषेधं शास्ति तद्ज्ञाप्यति आचार्यः पूर्वमृत्तौ व्यञ्जनस्य अनिवृत्तिः इति। पूर्वमृत्तौ व्यञ्जनस्य अनिवृत्तिः भवति इति रीत्या अत्र निषेध विषये तात्पर्यं वर्तते। अग्रे यावत् वार्तिककारः अत्र पूर्वपक्षवार्तिकम् उत्थापयति। तस्य तत्र द्वितीया भावे प्रथमा द्विर्वचनं प्रतिषिद्धत्वात्। तत्र द्वितीयस्य एकाचः अभावे यदा एवं भूतः कश्चन अजादि धातुः यत्र प्रथमः एकाच तु वर्तते किन्तु द्वितीयः एकाच नास्ति, तत्र किं स्यात्? यथा पूर्वमेव भूमिका विषये अस्माभिः उक्तमासीत्। यथा अट् इत्येव धातुः सामान्य रूपः यदा वर्तते लिटि सति तत्र आठ आठतुः आटु इति भवति। अट् इति समुदायस्य अट् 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 अतादे इति दीर्घे सवर्ण दीर्घे च कृते सति आट् इति रूपं भवति। अत्र अट् इति समुदायस्य द्वित्वं भवति, प्रथमस्य भवति। अतएव तत्र द्वितीया भावे प्रथमाद्विर्वचनं प्रतिषिद्धत्वात्। तत्र द्वितीयस्य एकाचः अभावे प्रथमद्विवचनं प्राप्नोति। आटतुः आटु यत्र दोषः दत्तः। किं कारणं? प्रतिषिद्धत्वात्। अजादिर्द्वितीयस्य इति प्रतिषेधात् इति कश्चन दोषम् उत्थापितवान्। अत्र दोष विषये कैयटस्य किञ्चित् विचारः वर्तते। सः कथ्यते अजादे इत्यजादि सामान्यदेशात् तत् द्वितीय द्विर्वचनम् आरभ्यमाणं प्रथम द्विर्वचनस्य बाधकम् इति यस्यामपि अजादि व्यक्तौ द्वितीयाभावात् द्वितीय द्विर्वचनाभावः तस्याम प्रथम द्विर्वचना प्रसंगः। अटि टिशत् इत्यादौ अजाद्याकृतौ विधीयमानं द्वितीय द्विर्वचनम् आटतुः इत्यादौ अपि प्रथम द्विर्वचनं बाधेत इति तर्कः। अप्राप्तिरेव तत्र प्रतिषेधत्वेन विवक्षिता इत्यर्थः। अत्र तद्युत्तमेव न स्यात्। यदा इत्थं कश्चन शङ्कते तदा भाष्यकारः समादधाति नैष दोषः सति तस्मिन् प्रतिषेधः सति द्वितीय द्विर्वचने प्रथमस्य प्रतिषेधः। अतएव पूर्वमुक्तमासीत् न प्रतिषेधः तत्र प्रतिषेधः तस्य नास्ति। एवमेव तत्र भाष्यकारः कथितवान् तत्र
किम पूर्वस्य निषेधः न भवति, द्वितीयस्य दुर्वचनम् आरभामहे इति उक्तमासीत्। तस्मिन् सति तस्मिन् प्रतिषेधः यदा द्वितीयः एकाच वर्तते तदा अजादिद्वितीयस्य प्राप्ति स्यात्। यदा द्वितीयः एकाच अस्त्येव नहीं तदा तु प्रथमा एव एकाचः हि वर्तते, तस्यैव द्वे भवतः। सति द्वितीये द्विर्वचने प्रथमस्य प्रतिषेधः। एतस्य व्याख्यानं कैयटः करोति। अजादेः इति व्यक्ति निर्देशः न तु आकृति निर्देशः। अतो न अयम् अपवादः अजादि मात्र निबन्धनः द्वितीयस्य एकाचः संभवम् अभिसमीक्ष्य प्रवर्तते। अर्थात अजादिषु धातुषु द्वित्व विषये अजादेर्द्वितीयस्य इत्यस्य तदैव प्रवृत्ति स्यात् यदा द्वितीयः एकाच तस्मिन् धातौ वर्तते। अत्र अजादिः इति कश्चन जातिनिर्देशः नास्ति। यः धातुः अजादित्वावच्छिन्नः तस्य द्वितीयस्य एकाचः भवतु, यत्र द्वितीयः एकाच नास्ति तस्य प्रथमस्यापि न भवतु, एवं नास्ति। सति द्वितीय दुर्वचने प्रथमस्य प्रतिषेधः। अतः अयम् अपवादः अजादिमात्र निबन्धनः द्वितीयस्य एकाचः समवायस्य प्रवर्ते। यत्र इदानीं द्वितीयः नास्ति तत्र अनुपजातनिमित्तः अपवादेव न प्रवर्तते इति प्रथमैकाचः द्विवचनम् उत्सर्गतः प्रवर्तते एव। तेन यस्यामेव अजादिव्यक्तौ द्वितीय द्विवचनं प्रवर्तते तस्यामेव प्रथम द्विवचनं बाध्यते, न अन्यस्याम्। जात्युपलक्षिता व्यक्तिः प्राधान्येन आश्रीयते, न तु जाति, अत्र जातिः नास्ति। तेन सर्वस्यामेव अजादिव्यक्तौ द्वितीयवत्याम् इदं शास्त्रं प्रवर्तते। यदा द्वितीयः एकाच भवेत् तदैव प्रवृत्तिः भवति। अतएव अत्र तादृशा अतः अत्र निषेधः न भवति। अट अश अद प्रभृतिषु अजादिषु धातुषु द्वितीयस्य एकाचः अभावात् प्रथमः यः एकात् तस्यैव द्वित्वं भवति, तस्य निषेधः न भवति इत्यर्थः। तेन आट आटतुः, आद आदतुः, आश आश्वतुः एवं बहुताः रूपविशेषाः तेषां तेषाम् अजादिधातूनां भवति इत्यर्थः। सति तस्मिन् क्षम्यताम्, अत्र अग्रे तावत् विचारः प्रवर्तते। सति तस्मिन् प्रतिषेध इति चेत् हलादिशेषे दोषः। अत्र विचारः प्रवर्तते। सति तस्मिन् प्रतिषेधः अर्थात यदा द्वितीयः एकाच वर्तते तदा प्रथमस्य एकाचः प्रतिषेधः भवति इति भवता चेत् उच्यते हलादिशेषे दोषः भवति। हलादिशेषे सति आद्ये हलि अनाद्यस्य हलो लोपः स्यात्। आद्ये हलि अनाद्यस्य हलः लोपः स्यात्, आद्यस्य न स्यात्। अत्रापि तथा विचारः वर्तते। इहैव स्यात् पपाच पपाठ इति। इह न स्यात् आट आटतुः आटु। किं तात्पर्यम्? अत्र उच्यते सति तस्मिन् प्रतिषेधे हलादिशेषः दोष, हलादिशेषे दोषः भवति। हलादिशेषे सति आद्ये हलि अनाद्यस्य हलः लोपः स्यात्। आदिहले शेषः स्यात्, अनादिहले हलः लोपः स्यात्। इहैव स्यात् पपाच पपाठ इति। इह न स्यात् आट आटतु आट। अर्थात यह अजादिः धातु तत्र हलादिशेषः भवति, आदिहल शिष्यते। पच धातोः पठ धातोः यत्र आदिः हल वर्तते तत्र हलादिशेषः भवति, अन्यस्य लोपः भवति। अट अश प्रभृतिषु धातुषु यत्र प्रथमस्य एकाचः द्वे भवतः तत्र हलादिशेषः कथं स्यात्? यतोहि तत्र आदिः अस्त्येव नहीं।
अर्थात् हलादिशेष इत्यस्य प्रवृत्तिः न स्यात्। तेन आट् आटतुः आटुः इत्यादि रूपाणि कथं स्युः इति कश्चन आक्षेपः अत्र समागतः। अत्रापि उच्यते, किमुच्यते? लोकवद्धलाधिशेषे। अत्र लोकः प्रमाणं वर्तते। अतएव पश्यामः वयं यत्र भाष्यकारः क्रीडया व्याकरणं शिक्षयति। कथं क्रीडया? लोकव्यवहारेणैव। अत्रापि कश्चन लोकव्यवहारः एवं भूतः वर्तते, येन अजादिषु धातुषु हलादिशेषः इत्यस्य प्रवृत्तिः भवति। तत् उच्यते, किमुच्यते? लोकवत् हलादिशेषे। लोकवद् हलादिशेषे सिद्धम्। तद् यथा लोके ईश्वरः आज्ञापयति ग्रामात् ग्रामान् मनुष्याः आनीयन्ताम्। अर्थात अन्यस्मात् ग्रामात् एतस्मान् ग्रामान् तत्र एतान् ग्रामान् मनुष्याः आनीयन्ताम् इत्युच्यते। अत्र अग्रे तत्रोक्तम् प्रागांगम ग्राम्येभ्यो ब्राह्मणा आनीयन्ताम्। तत्र प्राग आंगम ग्रामेभ्यः ब्राह्मणा आनीयन्ताम् इत्युच्यते। किन्तु किमस्ति? एवं निश्चप्रचं न भवति यत् सर्वेषु ग्रामेषु ब्राह्मणाः सन्तु एव, नापि भवन्ति। बहवः एवं भूताः ग्रामाः यत्र एकोऽपि ब्राह्मणः नास्ति। तत्र पूर्वं ब्राह्मणस्य आनयनं कथं भवितुम् अर्हति? यावद् ब्राह्मणस्य आनयनं तदा अन्यस्य आनयनं न स्यात्। किन्तु दृश्यते किम्? तत्र येषु ग्रामेषु ब्राह्मणाः न सन्ति, न तर्हि इदानीं ततो अन्यस्य अनयनं भवति। यथा तत्र क्वचिदपि ब्राह्मणस्य सत्ता सर्वत्र अब्राह्मणस्य निवर्तिका भवति, एवं इहापि क्वचिदपि हलाद्याः सन् सर्वस्य अनाद्यस्य हलः निवर्तको भवति। तात्पर्यं किमस्ति? यत्र यस्मिन् ग्रामे ब्राह्मणाः सन्ति तदा आदौ तेषाम् आनयनं जाते, अनन्तरम् अन्येषाम्। किन्तु यत्र ब्राह्मणाः न सन्ति तदा ब्राह्मण भिन्नाः क्षत्रियादयः ते आनीयन्ते इति दृश्यते। एवमेव अत्र यत्र अजादिहल वर्तते येषु धातुषु पच पठ प्रभृतिषु तत्र आदिहल शिष्यते, अन्ये हलः लुप्यन्ते। किन्तु यत्र आदिहल नास्ति, अच वर्तते, यथा अट् इति, अश इति, अद इति, एवं भूतेषु दासुषु तत्र आदि हलः अभावात् अन्ये हलः लुप्यन्ते। अर्थात् हलादिशेषः इति सूत्रं यः वर्तते तत्र कार्यद्वयं विदधाति। चेत् आदि हल विद्यते तर्हि तं स्थापयति। ये तद्भिन्नाः हलाः सन्ति तेषां लोपं विदधाति। अतः यत्र आदि हल नास्ति तत्र द्वितीयस्य विधानस्य स्थितिर्भवति। यत्र आदिहल भवति तत्र प्रथम विधानस्य द्वितीय विधानस्य उभयोः तत्र स्थितिः भवति इति तात्पर्यं वर्तते। अतएव अत्र उच्यते यथा तत्र क्वचिदपि ब्राह्मणसत्ता सर्वत्र अब्राह्मणस्य निवर्तिका भवति, एवं यापि क्वचिदपि हलाद्यः सन् सर्वस्य अनाद्यस्य हलः निवर्तको भवति। तात्पर्यमस्ति येषु ग्रामेषु ब्राह्मणाः सन्ति तत्र प्रथमं ब्राह्मणाः आनीयन्ते, अन्ये पश्चात् आनीयन्ते इति कथनम्। किन्तु यत्र ब्राह्मणाः न सन्ति तत्र प्राथम्यतया ये अन्ये क्षत्रियादयः ते क्रमशः आनीयन्ते इति भवति। एवम् एतस्य
समाधानं भगवता भाष्यकारेण लोकव्यवहारेण विहितम्। अग्रे तावत् वार्तिकं वर्तते क्वचित् अन्यत्र लोप इति चेत् द्विर्वचनम्। क्वचित् अन्यत्र लोपः इति चेत् द्विर्वचनमपि एवं प्राप्नोति। क्वचिदपि द्वितीयासन् सर्वस्य प्रथमस्य निवर्तकः स्यात्। अत्र क्वचित् अन्यत्र लोप इति चेत् द्विर्वचनम्, क्वचित् अन्यत्र लोपः इति चेत् द्विर्वचनमपि एवं प्राप्नोति। किं तात्पर्यम्? अर्थात् क्वचिदपि द्वितीयः सन् सर्वस्य प्रथमस्य निवर्तकः स्यात्। सर्वत्र यत्र कश्चन द्वितीयः क्वचित् कश्चित् वर्तते सः विद्यमानः सन् सर्वस्य प्रथमस्य निवर्तकः स्यात्। कथम्? अत्र सर्वस्य नाम सर्वधातु संबंधिनः इति तात्पर्यं वर्तते। समाधानम् एतस्य भाष्यकारः वदति तस्मात् अस्तु सति तस्मिन् प्रतिषेध इत्येव। ननु चोक्तं सति तस्मिन् प्रतिषेधः इति चेत् हलादिशेषे दोषः स्यात् प्रतिविधास्यते हलादिशेषे। अर्थात अत्र सत्यादौ तस्य शेषत्वम् अन्यस्य लोपत्वम्। यत्र प्रथमः हल नास्ति आदि हल नास्ति तर्हि तद्भिन्नस्य लोपः भवति इति तात्पर्यम्। तस्मात् अस्तु सति तस्मिन् प्रतिषेध इत्येव। ननु चोक्तं सति तस्मिन् प्रतिषेधः इति चेत् हलादिशेषे दोषः स्यात् प्रतिविधास्यते हलादिशेषे इति भाष्यकारः कथयति। अर्थात् व्यक्तिपक्षे एवम् आश्रियते। हलादिशेषे तु जातिपक्षः सर्वोऽपि हल् लुप्यते इत्यर्थः। व्यक्तिपक्षेऽपि वा प्रतिविधास्यते अहलाभ्यासः भवति तत् आदिः शेष इत्यत्र षष्ठी एव रूपेण अत्र कश्चन भूयान् विचारः एतस्मिन् सूत्रे सञ्जातः। अग्रे तावत् सूत्रं वर्तते नन्द्राः संयोगादयः। नन्द्राः संयोगादयः इति सूत्रविषये काशिकाकारः कथयति यत् अत्र अजादेर् द्वितीयस्य इत्यस्मात् सूत्रात् द्वितीयस्य इत्यस्य अनुवृत्तिर्भवति। तदा उच्यते द्वितीयस्य एकाचः अवयवभूतानां नन्द्राणाम् अर्थात् नदराणां तदन्तर्भावात् प्राप्तं द्विर्वचनं प्रतिषिध्यते। अवयवभूतानां नन्द्राणां तदन्तर्भावात् प्राप्तं द्विर्वचनं प्रतिषिध्यते। अर्थात यत्र द्वितीय एकाच्त्वेन यः समुदायः चितः तस्मिन् समुदाये चेत् नकारः दकारः रेफः तर्हि तस्य द्वित्वं न भवति इत्यर्थः। नकार दकार रेफाः द्वितीयाकाचः अवयवभूताः संयोगादयः न द्विरुच्यन्ते। यथा उन्दीति धातु वर्तते। अतः नदरा संयोगः अत्र आदित्वेन यदा दकारः नकारः वर्तते तस्य द्वित्वं न भवति, दकारस्य द्वित्वं भवति। अतः उन्दीति दि इत्यस्य संयुक्तस्य अतएव संयोगावयवः न द्विरुच्यन्ते इत्यर्थः। तो संयोगः कः भवति? यः आदि भवति स तत्र संयुज्यते अपरेण सह। उन्दी इत्यत्र नकारः संयुज्यते दकारेण, अतः नकारस्य द्वित्वं न भवति। उन्दी दिशति अत्र दि इत्यस्य भवति। एवं अड्डि दिशति अत्र दकारः वर्तते अदड्डि इति, दकारस्य द्वित्वाभावः भवति। एवमेव अर्चिचिषति अतः अर्च धातु अतः रेफा भवति संयोगादि, तस्यापि अत्र तत्र द्वित्वं न भवति। तो एवं एतत् सूत्रस्य विषये
अग्रे तत्र विचारः भवति। इन्द्राः इति किम्? इचिचिक्षते अत्र ईक्ष धातु, अत्रापि संयोगो वर्तते, किन्तु नद्रः नास्ति, अतः तत्र निषेधः न भवति। ईक्षदर्शन इति धातु। संयोगादः इति किम्? प्राणिनिषति, अत्र नकारः वर्तते किन्तु तत्र संयोगः नास्ति, अतः अत्र प्रवृत्तिः न भवति। अनितेः अर्थात अनित नित संबंधी न स्यात् इति तत्र इकारि संज्ञक विषयः न भवति। उभौ साभ्यासस्य इतिडत्वं वर्तते। अजादिरित्येव, अजादि इत्यस्य कथनं भवत्येन विद्रासति, दिद्रासति, क्षमतां दिद्रासति, अत्र दोषः न भवति, अत्र भवति। तो हि अजादि विषये अयं नियमः। तेन दिद्रासति अत्र द्रा धातुः वर्तते। अत्र द्रा धातोः अत्र दकारस्य द्युत्तमं भवति संयोगादित्वादपि। दकारस्यापि अयं प्रतिषेधः वक्तव्यः इति अत्र उक्तं वर्तते। तो अजादेरित्येव दिद्रास्यति। केचित् अजादेः इत्यपि पंचम्यन्तं कर्मधारयम् अनुवर्तयन्ति इत्यपि स्वरूपम्। तस्य प्रयोजनम् इन्द्रद्रीयीषति इत्यत्र वक्तव्यम्। अजादेः अनन्तरत्वाभावात् दकारः द्विरुच्यते एव, नकारः न द्विरुच्यते। इन्द्रमिच्छति क्यच तदन्तात् इन्द्रियूतुमिच्छति इति सन्, अत्र सन् भवति। वकारस्यापि अयं प्रतिषेधः वक्तव्यः। उब्ज इत्यत्र वकारस्य द्वित्वं न भवति। यदा वकारोपधः उब्जी रूपं रूप उब्जिः उपदिश्यते तदायं प्रतिषेधः। यदा दकारोपधः एवं भूतः कश्चन उपदेशः वर्तते तद्विषये तु न वक्तव्यम्। वत्वं तु तदा दकारस्य विधातव्यम्। वत्व विचार तत्र दकारस्य भवति। एवमेव यकार परस्य रेफस्य प्रतिषेधः न भवति, तस्य द्वित्वं भवत्येव। यथा जरार्यते इत्यत्र यगन्ते चिरि धातोः यगन्त विषये। अर्थे अट्यति शूर्णोति उपसंख्यानम् इति यङ् भवति। तत्र यङि च इति गुणः ततो द्विर्वचनम्। ईर्षते तृतीयस्य द्वे भवतः इति वक्तव्यम् इति वार्तिकं वर्तते। कस्य तृतीयस्य? उच्यते केचिदाहुर्व्यञ्जनस्य तृतीयस्य। ईर्ष्य ईशति। अपरे पुनः तृतीयस्य एकाचः अत्र दत्तं भवति इति ईशीषति एवं रूपेण समाधानं दत्तवन्तः। खण्डादीनां तो एवं अग्रे तावत् वार्तिकं वर्तते। वा नाम धातूनां तृतीयस्य एकाचो द्वे भवतः इति वक्तव्यम्। अश्वी ईषत् नाम धातूनां विषये न तु प्रथमस्य न तु द्वितीयस्य तृतीयस्य एकाचः द्वे वक्तव्यम्। अश्वी ईषति, अश्वी अशिश्वी ईषति एव रूपेण। अपरे कथयन्ति यथेष्टं नाम धातु वक्तव्यं। नाम धातु विषयेपि अयं विचारः भवति। तेन पुपुत्री ईषति, पुत्री ईषति। एवं तत्र विचारः जायते। अत्रैव भाष्यकार तत्र काशिकारः व्याख्याति यथेष्टं नाम धातुषिति वक्तव्यम्। नाम धातु विषये यथेष्टं प्रथमस्य वा द्वितीयस्य वा तृतीयस्य वा कस्यापि अत्र प्रथमस्य एकाचः द्वितीयस्य तृतीयस्य एकाचः सर्वस्यापि तत्र तेन किं स्यात्? पुत्री ईषति। अत्र एवं
अत्र पुत्री ईशति, पुत्री ईशति, तो एवं अग्रे उच्यते पुत्री ईशति, पुत्री ईशति, पुत्री ईशति, पुत्री ईशति एवं रूपेण एते प्रयोगाः अत्र दत्ताः सन्ति। अर्थात् नामधातुषु विषये यथेष्टं द्वित्वं भवितुमर्हति। प्रथमस्य एकाचः, द्वितीयस्य एकाचः, तृतीयस्य एकाचः। तो एवं अत्र विचारः काशिका ग्रन्थे दत्तं वर्तते नन्द्राः संयोगादः इति विषये। भाष्यकारः एतस्मिन् सूत्रे विषये किं कथयति तावत् वयं विचारयामः। भाष्यकारस्य प्रथमः एव प्रश्नः भवति, किमर्थम् इदम् उच्यते? एतत् सूत्रं किमर्थम् उच्यते? किं प्रयोजनं नाम एतस्य सूत्रस्य? यतो हि पूर्वस्याचः व्यञ्जनानि इति पूर्वपक्षः। तत्र नटभार्यावत् व्यञ्जनानि भवन्ति, प्रथमस्यैव अवयवः भवति, द्वितीयस्यापि, प्रथमस्य एकाचोपि एकाचः अवयवः भवति, द्वितीयस्य एकाचः अपि अवयवः भवितुमर्हति। तेन यदा अट्मात्रं धातुरूपं वर्तते तदा टकारः अकारेण समसम्बन्धः तत्र लीड् धातुरनभ्यासे द्वितीये सति अट् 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 इत्येवं रूपेण दत्तं भवति। यदा स एव अट् धातुः सन्नन्तः भवति, इडागमे सति अटिश इति भवति, तदा द्वितीयस्य एकाचः भवति या इ इति तस्य अवयवः सन् द्वितीय एकाचस्य अवयवरूपः टकारः टी इति भवति, तदा टी टी इत्यस्य द्वित्वं भवति। तो एवं नटभार्यावत् व्यञ्जनानि भवन्ति इति उत्तरम् अत्र दत्तम् आसीत् पूर्वसूत्रे, अर्थात् अजादिर्द्वितीयस्य इति सूत्रविषये। एतस्य सूत्रस्य प्रयोजनं वक्ति वार्तिककारः इन्द्रादेर्द्विवचन प्रसंगस्तत्र इन्द्राणां प्रतिषेधः। यदा संयोगादिभूतस्य नकारस्य रेफस्य दकारस्य एकाच अवयवत्वेन स्थितिर्भरते अर्थात् द्वित्वं प्राप्नोति, तदा संयोगादीनां नकार दकार रेफाणां प्रतिषेधः वक्तव्यः, अर्थात् तेषां द्वित्वं न भवति। अग्रेपि अपरं वार्तिकं वर्तते, ईर्ष्यतेस्तृतीयस्य द्वे भवतः। ईर्ष्य धातु तत्र तृतीयस्य एकाचः द्वे भवतः इति वक्तव्यम्। अत्र ईर्ष्य इत्यत्र केचिदाहुः एकाचः इति, अर्थात् द्वितीयस्य एकाचः भवति, अपरः तृतीयस्य व्यञ्जनस्य द्वित्वं भवति। अत्र एवं भवति, ईर्ष्य धातुः वर्तते। ईर्ष्य इत्यत्र यदा सन् प्रत्ययः तदा ईर्ष्य अत्र, यतो हि अत्र द्वितीय अजादिर्द्वितीय से द्वितीय से अत्र प्राप्नोति, तो अत्र तृतीयस्य एकाचः स्यात्। ईर्ष्य अत्र सन् इति सकारः भवेत्, अर्थात् सनः सकारस्य, यतो हि सन्निगो इति सन्नन्तस्य यगन्तस्य द्वित्वं भवति, तर्हि सम्पूर्णः सन्नन्त समुदायः एव अत्र उद्देश्यत्वेन घटते, तेन सकारस्य द्वित्वं भवति। तेन ईर्षीषति इति रूपं जायते। यदा कथयति कश्चन तृतीयस्य व्यञ्जनस्य एकाच व्यञ्जन घटितस्य एकाचः द्वित्वं भवति, तर्हि ईर्ष्य इत्यत्र ई इत्यस्य द्वित्वे सति
ईर्षि ईर्षति इति रूपेण प्रयोगः भवति। एवं कण्ड्वादीनां च तृतीयस्य द्वे भवतः इति वक्तव्यम्। अत्र कण्ड्वादिगणे अत्र कण्ड्वादिभ्यो यक् इति सति कण्डूय इति भवति, तदा सन् प्रत्ययः। अत्रापि तृतीयः एकाच भवति इ इति, यतोहि अत्र सन् प्रत्ययः इडागमः कण्डूईश इति स्यात्। अत्र तृतीयस्य एकाचः इ इत्यस्य द्वित्वं भवति, तेन कण्डूई ईशति असूई ईशति एवं रूपेण प्रयोगः भवति। अत्र अपरमपि एकं वार्तिकं वर्तते, वा नाम धातूनां तृतीयस्य द्वे भवतः इति वक्तव्यम्। अश्वी ईशति अशिश्वी ईशति, अर्थात कदाचित् प्रथमस्य क्षम्यतां कदाचित् द्वितीयस्य एकाचः द्वित्वं, कदाचित् तृतीयस्य एकाचः। नाम धातूनां वैकल्पिकम् अत्र स्वरूपं वर्तते। यदा तृतीयस्य एकाचः भवति तेन इ इत्यस्य द्वित्वं, तो अश्वी ईशति इति भवति। यदा द्वितीयस्य एकाचः तदा श्वी इत्यस्य द्वित्वं, तेन अशिश्वी ईशति इति रूपं भवति। अथवा यथेष्टं वा यस्य द्वित्वकर्तुः यादृशी इच्छा तस्य विद्युत्तम भवति, प्रथमस्य वा द्वितीयस्य वा तृतीयस्य वा। यथेष्टं वा नाम धातूनां यथा आत्मानं पुत्रम् इच्छति इति पुत्री यति इति भवति। पुत्रीय इति धातु स्वरूपं नाम धातु विषय। तत्र सन् प्रत्ययः पुत्री य स इति, अत्र इडागमिष्यति पुत्री ईश इति भवति। अत्र प्रथमः एकाचः चेत् द्वित्वं तर्हि पुपुत्री ईशति इति भवति। यदा द्वितीयः एकाचः द्वित्वं भवति तदा पुतित्री ईशति इति रूपं भवति। यदा तृतीयस्य एकाचः द्वित्वं तदा पुत्री ईशति इति रूपं भवति। तो एवं नाम धातु विषये, कण्ड्वादि विषये, ईर्ष धातु विषये द्वित्वानां कथं स्वरूपं भवितुमर्हति, कुत्र स्थितानां नन्द्राणां संयोगादीनां द्वित्वं भवति क्वचित् न भवति इति सर्वं सम्यक्तया साधुतया भगवता भाष्यकारेण विचारितम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।